अथ शिव अष्टोत्तर शतनाम स्तोत्रमा ध्यानम ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलांगं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्वबीजं निखिल भयहरं पंचवक्त्रं त्रिनेत्रम् शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपालिः कामारी रन्धकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियः स्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविरयज्ञमयः सोमः पञ्चवक्त्रः सदा शिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरु व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिस्थाणुर्हिरबुद्ध्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्ध विग्रहः शाश्वतः खण्डपरशु रजपास विमोचकः मृडः पशु पतिर्देवो महादेवो व्ययः प्रभुः पूषदन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्त तारकः परमेश्वरः इमानि दिव्यनामानि जप्यन्ते सर्वदा मया नामकल्पलतेयं मे सर्वाभीष्टप्रदायिनी नामान्येतानि सुभगे शिवदानि न संशयः वेद सर्वस्वभूतानि नामन्येतानि वस्तुतः एतानि यानि नामानि तानि सर्वार्थदान्यतः जप्यन्ते सादरं नित्यं मया नियमपूर्वकं वेदेषु शिवनामानि श्रेष्ठान्यगहराणि च वेदेषु शिवनामानि श्रेष्ठान्यगहराणि च सन्त्यनन्तानि सुभगे वेदेषु विविधेष्वपि तेभ्यो नामानि संगृह्य कुमाराय महेश्वरः अष्टोत्तरसहस्रं तु नाम्नामुपदिशत्पुरा। अथ शिव अष्टोत्तर शतनाम स्तोत्रमा ध्यानम ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलांगं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्वबीजं निखिल भयहरं पंचवक्त्रं त्रिनेत्रम् शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः
उग्रः कपालिः कामारी रन्धकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषांको वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियः स्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पंचवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो नघः भुजंगभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरा रातिर्भगवान् प्रमथाधिपः मृत्युंजयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरु व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिस्थाणुर्हिरबुद्ध्यो दिगंबरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्ध विग्रह शाश्वतः खंडपरशु रजपास विमोचकः मृडः पशु पतिर्देवो महादेवो व्ययः प्रभुः पूषदन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रधोनन्त तारकः परमेश्वरः इमानि दिव्यनामानि जप्यन्ते सर्वदा मया नामकल्पलते यम्मे सर्वाभीष्टप्रदायिनी नामान्येतानि सुभगे शिवदानि न संशयः वेद सर्वस्वभूतानि नामन्येतानि वस्तुतः एतानि यानि नामानि तानि सर्वार्थदान्यतः जप्यन्ते सादरं नित्यं मया नियमपूर्वकं वेदेषु शिवनामानि श्रेष्ठान्यगहराणि च वेदेषु शिवनामानि श्रेष्ठान्यगहराणि च सन्त्यनन्तानि सुभगे वेदेषु विविधेष्वपि तेभ्यो नामानि संगृह्य कुमाराय महेश्वरः अष्टोत्तरसहस्रं तु नाम्नामुपदिशत्पुरा अथ शिव अष्टोत्तर शतनाम स्तोत्रम ध्यानम ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलांगं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम् शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपालिः कामारी रन्धकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषांको वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियः स्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पंचवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो नघः भुजंगभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरा रातिर्भगवान्
भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरु व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्थाणुर्हिरबुद्ध्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्ध विग्रहः शाश्वतः खण्डपरशु रजपास विमोचकः मृडः पशु पतिर्देवो महादेवो व्ययः प्रभुः पूषदन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्त तारकः परमेश्वरः इमानि दिव्यनामानि जप्यन्ते सर्वदा मया नामकल्पलतेयं मे सर्वाभीष्टप्रदायिनी नामान्येतानि सुभगे शिवदानि न संशयः वेद सर्वस्वभूतानि नामन्येतानि वस्तुतः एतानि यानि नामानि तानि सर्वार्थदान्यतः जप्यन्ते सादरं नित्यं मया नियमपूर्वकं वेदेषु शिवनामानि श्रेष्ठान्यगहराणि च वेदेषु शिवनामानि श्रेष्ठान्यगहराणि च सन्त्यनन्तानि सुभगे वेदेषु विविधेष्वपि तेभ्यो नामानि संगृह्य कुमाराय महेश्वरः अष्टोत्तरसहस्रं तु नाम्नामुपदिशत्पुरा अथ शिव अष्टोत्तर शतनामस्तोत्रम् ध्यानम् ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नम् पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम् शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपालिः कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियः स्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविरयज्ञमयः सोमः पञ्चवक्त्रः सदा शिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरा रातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरु व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्थाणुर्हिरबुद्ध्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्ध विग्रहः शाश्वतः खण्डपरशु रजपास विमोचकः मृडः पशु पतिर्देवो महादेवो व्ययः प्रभुः पूषदन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्त तारकः परमेश्वरः इमानि दिव्यनामानि जप्यन्ते सर्वदा मया नामकल्पलतेयं मे सर्वाभीष्टप्रदायिनी नामान्येतानि सुभगे
शिवदानि न संशयः वेद सर्वस्वभूतानि नामन्येतानि वस्तुतः एतानि यानि नामानि तानि सर्वार्थदान्यतः जप्यन्ते सादरं नित्यं मया नियमपूर्वकं वेदेषु शिवनामानि श्रेष्ठान्यगहराणि च वेदेषु शिवनामानि श्रेष्ठान्यगहराणि च सन्त्यनन्तानि सुभगे वेदेषु विविधेष्वपि तेभ्यो नामानि संगृह्य कुमाराय महेश्वरः अष्टोत्तरसहस्रं तु नाम्नामुपदिशत्पुरा अथ शिव अष्टोत्तर शतनाम स्तोत्रम ध्यानम ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम् शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपालिः कामारी रन्धकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियः स्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदा शिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरु व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिस्थाणुर्हिरबुद्ध्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्ध विग्रहः शाश्वतः खण्डपरशु रजपास विमोचकः मृडः पशु पतिर्देवो महादेवो व्ययः प्रभुः पूषदन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्त तारकः परमेश्वरः इमानि दिव्यनामानि जप्यन्ते सर्वदा मया नामकल्पलतेयं मे सर्वाभीष्टप्रदायिनी नामान्येतानि सुभगे शिवदानि न संशयः वेद सर्वस्वभूतानि नामन्येतानि वस्तुतः एतानि यानि नामानि तानि सर्वार्थदान्यतः जप्यन्ते सादरं नित्यं मया नियमपूर्वकं वेदेषु शिवनामानि श्रेष्ठान्यगहराणि च वेदेषु शिवनामानि श्रेष्ठान्यगहराणि च सन्त्यनन्तानि सुभगे वेदेषु विविधेष्वपि तेभ्यो नामानि संगृह्य कुमाराय महेश्वरः अष्टोत्तरसहस्रं तु नाम्नामुपदिशत्पुरा अथ शिव अष्टोत्तर शतनाम स्तोत्रम ध्यानम ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरा
भीतिहस्तं प्रसन्नम् पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम् शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपालिः कामारी रन्धकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियः स्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविरयज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरु व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिस्थाणुर्हिरबुद्ध्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्ध विग्रह शाश्वतः खंडपरशु रजपास विमोचकः मृडः पशु पतिर्देवो महादेवो व्ययः प्रभुः पूषदन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रधोऽनन्त तारकः परमेश्वरः इमानि दिव्यनामानि जप्यन्ते सर्वदा मया नामकल्पलते यम्मे सर्वाभीष्टप्रदायिनी नामान्येतानि सुभगे शिवदानि न संशयः वेद सर्वस्वभूतानि नामन्येतानि वस्तुतः एतानि यानि नामानि तानि सर्वार्थदान्यतः जप्यन्ते सादरं नित्यं मया नियमपूर्वकं वेदेषु शिवनामानि श्रेष्ठान्यघहराणि च वेदेषु शिवनामानि श्रेष्ठान्यघहराणि च सन्त्यनन्तानि सुभगे वेदेषु विविधेष्वपि तेभ्यो नामानि संगृह्य कुमाराय महेश्वरः अष्टोत्तरसहस्रं तु नाम्नामुपदिशत्पुरा अथ शिव अष्टोत्तर शतनामस्तोत्रम् ध्यानम् ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम् शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपालिः कामारी रन्धकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः
कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियः स्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदा शिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरा रातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरु व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिस्थाणुर्हिरबुद्ध्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजपाशविमोचकः मृडः पशु पतिर्देवो महादेवो व्ययः प्रभुः पूषदन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्त तारकः परमेश्वरः इमानि दिव्यनामानि जप्यन्ते सर्वदा मया नामकल्पलतेयं मे सर्वाभीष्टप्रदायिनी नामान्येतानि सुभगे शिवदानि न संशयः वेद सर्वस्वभूतानि नामन्येतानि वस्तुतः एतानि यानि नामानि तानि सर्वार्थदान्यतः जप्यन्ते सादरं नित्यं मया नियमपूर्वकं वेदेषु शिवनामानि श्रेष्ठान्यगहराणि च वेदेषु शिवनामानि श्रेष्ठान्यगहराणि च सन्त्यनन्तानि सुभगे वेदेषु विविधेष्वपि तेभ्यो नामानि संगृह्य कुमाराय महेश्वरः अष्टोत्तरसहस्रं तु नाम्नामुपदिशत्पुरा।